अथ 64तमः सर्गः। तदुक्तमतिकायस्य बलिनो बहुशालिनः कुम्भकर्णस्य वचनम् श्रुत्वोवाच महोदरः। कुम्भकर्णकुले जातो धृष्टः प्राकृतदर्शनः अवलिप्तो न शक्नोषि कृत्यम् सर्वत्र वेदितुम्। न हि राजा न जानीते कुम्भकर्णनयानयौ त्वम् तु कैशोरकाद्धृष्टः केवलम् वक्तुमिच्छसि। स्थानम् वृद्धिम् च हानिम् च देशकालविधानवित् आत्मनश्च परेषाम् च बुध्यते राक्षसर्षभः। यत्त्वशक्यम् बलवता वक्तुम् प्राकृतबुद्धिना अनुपासितवृद्धेन कः कुर्यात्तादृशम् बुधः। यांस्तु धर्मार्थकामांस्त्वम् ब्रवीषि पृथगाश्रयान् अवबोद्धुम् स्वभावेन न हि लक्षणमस्ति तान्। कर्म चैव हि सर्वेषाम् कारणानाम् प्रयोजनम् श्रेयः पापीयसाम् चात्र फलम् भवति कर्मणाम्। निःश्रेयसफलावेव धर्मार्था वितरावपि अधर्मानर्थयोः प्राप्तम् फलम् च प्रात्यवायिकम्। ऐहलौकिकपारक्यम् कर्म पुंभिर्निषेव्यते कर्माण्यपि तु कल्याणि लभते काममास्थितः। तत्र क्लुप्तमिदम् राज्ञा हृदि कार्यम् मतञ्चनः शत्रौ हि साहसम् यत्तत् किमिवात्रापनीयते। एकस्यैवाभियाने तु हेतुर्यः प्राहृतस्त्वया तत्राप्यनुपपन्नम् ते वक्ष्यामि यदसाधु च। येन पूर्वम् जनस्थाने बहवोऽति बलाहताः राक्षसा राघवन्तम् त्वम् कथमेको जयिष्यसि। ये पूर्वम् निर्जितास्तेन जनस्थाने महौजसः राक्षसांस्तान् पुरे सर्वान् भीतानद्य न पश्यसि। तम् सिंहमिव सङ्क्रुद्धम् रामम् दशरथात्मजम् सर्पम् सुप्तमहो बुद्ध्वा प्रबोधयितुमिच्छसि। ज्वलन्तम् तेजसा नित्यम् क्रोधेन च दुरासदम् कस्तम् मृत्युमिवासह्यमासादयितुमर्हति। संशयस्थमिदम् सर्वम् शत्रोः प्रतिसमासने एकस्य गमनम् तात न हि मे रोचते भृशम्। हीनार्थस्तु समृद्धार्थम् कोरिपम् प्राकृतम् यथा निश्चितम् जीवितत्यागे वशमानेतुमिच्छति। यस्य नास्ति मनुष्येषु सदृशो राक्षसोत्तमा कथमाशंससे योद्धुम् तुल्येनेन्द्रविवस्वतोः। एवमुक्त्वा तु संरब्धम् कुम्भकर्णम् महोदरः उवाच रक्षसाम् मध्ये रावणम् लोकरावणम् लब्ध्वा पुरस्ताद्वैदेहीम् किमर्थम् त्वम् विलम्बसे। यदीच्छसि तदा सीता वशगाते भविष्यति। दृष्टः कश्चिदुपायो मे सीतोपस्थानकारकः रुचितश्चेत् स्वया बुद्ध्या राक्षसेन्द्र ततः शृणु। अहम् द्विजिह्वः संह्रादी कुम्भकर्णो वितर्दनः पञ्चरामवधायैते निर्यान्तीत्यवघोषय। ततो गत्वा वयम् युद्धम् दास्यामस्तस्य यत्नतः जेष्यामो यदि ते शत्रून्नोपायैः कार्यमस्ति नः। अथ जीवति नः शत्रुर्वयम् च कृतसंयुगाः ततः समभिपत्स्यामो मनसा यत्समीक्षितम्। वयम् युद्धादिहैष्यामो युधिरेण समुक्षिताः विदार्य स्वतनुम् बाणैरामनामाङ्कितैः शरैः। भक्षितो राघवोऽस्माभिर्लक्ष्मणश्चेति वादिनः ततः पादौ ग्रहीष्यामस्त्वम् नः कामम् प्रपूरय। ततो वघोषय पुरे गजस्कन्धेन पार्थिव। हतो रामः सह भ्रात्रा ससैन्य इति सर्वतः प्रीतो नाम ततो भूत्वा भृत्यानाम् त्वमरिन्दमा। भोगांश्च परिवारांश्च कामान् वसु च दापय। ततो माल्यानि वासांसि वीराणामनुलेपनम् पेयम् च बहुयोधेभ्यः स्वयम् च मुदितः पिब। ततोऽस्मिन् बहुलीभूते कौलीने सर्वतो गते भक्षितः ससुहृद्रामो राक्षसैरिति विश्रुते। प्रविश्याश्वास्य चापि त्वम् सीताम् रहसि सान्त्वयन्
धनधान्यैश्च कामैश्च रत्नैश्चैनाम् प्रलोभय अनयोपधया राजन् भूयः शोकानुबन्धया अकामात् त्वद्वशम् सीता नष्टनाथा गमिष्यति रमणीयम् हि भर्तारम् विनष्टमधिगम्य सा नैराश्यात् स्त्रीलघुत्वाच्च त्वद्वशम् प्रतिपत्स्यते सा पुरा सुखसंवृद्धा सुखार्हा दुःखकर्षिता त्वय्यधीनम् सुखम् ज्ञात्वा सर्वथैव गमिष्यति एतत् सुनीतम् मम दर्शनेन रामम् हि दृष्ट्वैव भवेदनर्थः इहैव ते सेत्स्यति मोत्सुको भूर्महानयुद्धेन सुखस्य लाभः अनष्टसैन्यो ह्यनवाप्तसंशयो रिपुम् त्वयुद्धेन जयम् जनाधिपः यशश्च पुण्यम् च महान्महीपते श्रियम् च कीर्तिम् च चिरम् समश्नुते इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 64तमः सर्गः।